नमस्कार। यस्य स्मरणमात्रेण जनं संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय बुभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैश्वम्पायनुवाच श्रुत्वा धर्मानैशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनुं पुनरभ्यभाषत कि युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्यापेकं परायणम् अस्त्वं कर्मचन्ता प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्मर्जनं संसारबन्धनात्। भीष्मवाच जगत्प्रभु देवदेवानन्तं पुरुषोत्तमम् अस्त्वं नाम सहस्रेण पुरुषसत्तोतितः चमेव तमेव चर्च नित्यं भक्त्या पुरुषं व्ययं ध्यानस्तु मनमस्यश्च यजमानमस्तमेव च अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षमस्त्व नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कृतिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्वा पुण्डरीकाक्षयस्तर्वैर्चीर्णः सदा। परमं यो महतेज परमं यो महतप परमं यो महत्ब्रह्मं परमं यो प्रायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यापिता यतः सर्वाणि भूतादि भक्त्यादि जुगागमे यस्य मेस्य प्रलयं यान्ति पुण्डेव जुक्षयेल तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभवापहं यानि नामानि गवनानि विख्यातानि महात्मनं ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं जोगिवृद्यार्णगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं। श्री विष्णु सहस्रनाम स्तोत्र प्रारंभ। ओम विश्वं विष्णु वषट्कारो भूतिभवत् प्रभु भूतकृद भूतवृद भावभूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वर नरसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वः सर्वः शिव स्थानुर्भूतानिर्निधिभ्यः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर शम्भु शम्भुरादित्य पुष्पराक्षो महा अश्विन अनादिनिधनो धाता विधाता धातुरुत्तमम् अप्रमेयो ऋषिकेश पदम नाभोर्मन प्रभु विश्वकर्मा मनु अस्त्विष्ठा अस्त्वीरो ध्रुव अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतनर्दनः प्रभुतस्त्रिकुब्धामं पवित्रं मङ्गलं परमः ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वरो विकर्मी धन्वी मेधावी विक्रमक्रम अनुतमो दुराकर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं सर्व विश्वरेता प्रजा भव अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिर् सर्वाधिर्च्युत बिरसा कपिर्मे आत्मा सर्वजगोपनिःसृत वसुर्वसु मना सत्य समात्मा समेतः सम अमोघ पुण्डरीकाक्षो वृषक्रमा वृषाकृते रुद्रो बहुशिरा बभ्रुर्विश्वजोनि शुचिस्रवा अमृतः शाश्वतस्थानुर्वरारोहो महातपा सर्वगः सर्वविद भानुर्विश्वक्षेणो जनार्दन वेदो वेद वेद व्यंगो वेदांगो वेदवित् कपि लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्व्यूह चतुर्दष्ट चतुर्भुज भ्राजिर्विष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिज अनको विजयो जेता विश्वजोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुर्मोघ शुचिरुर्जित अतीन्द्र संग्रह सर्गोदीर्तात्मा नियमो यम विरह वैधो वैध सदा योगी विरह माधव मधु अतीन्द्रियो महामायो महोत्साहो महाबल महाबुद्धिर्महाप्रियो महाशक्तिर्महाधुति अनिर्दिष्ट बपु श्रीमान में आत्मा महादृधिक महेश्वासो महिभ्रता श्रीनिवास सतां गति अनिरुद्धसुरानन्दो गोविन्दो गोविन्दाम्पति मर्चिर्दमनो हंस सुवर्णो भुजगोतमं हिरण्यनाभ सुतपः पद्मनाभः प्रजापति अमृतो सर्वदेह सिंह संधाता संधिमान स्त्र अजो दुर्मशनः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रम निमिषो निमिषः स्रगवि वाचस्पतिरुदारदे अग्रमणि ग्रामणि श्रीमान् न्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवृद मर्दन अह संवर्तको वह्निर्नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुक् विभु सत्यकर्ता सत्यकृतः साधु जनुर्नारायण नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्ट कृक्षुचि सिद्धार्थ सिद्धि संकल्प सिद्धिदः सिद्धि साधन वृषाहि वृषभो विष्णुर् वृषप्रभा वृषोदर वर्धमानो वर्धमानश्च विविक्त श्रुतिसागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बृहद्रुप सिपिभिष्ट प्रकाश। कासन। ओजेस्तोजो धुतिधर प्रकाशात्मा प्रतापन रिद्ध स्पष्टाक्षरो मंत्रश्च चंद्रास्कर सुरभास्कर धुति अमृतांशुद्भव भानु सस्बिंदु सुरेश्वर औषधम जगत सेतु सतधर्म पराक्रम भूत भव नाथ पौन पावनो नल काम हा काम कृत कांत काम काम प्रद प्रभो जुगाधिकृत जुगावर्तो नैक मायो महासन अदृश्यो व्यक्त रूपश्च सहस्रजित नंदित इष्टो विशिष्ट शिष्टिस शिखंडी नवसो वृष क्रोध आक्रोध कृत कर्ता विश्वबाहु महिधर अच्युत प्रथित प्राण प्राणदो वासमानुज अपाम निधिर्धिष्ठानं प्रमतः प्रतिष्ठित अस्कंद स्कंदरो दुर्यो वरदो वायुवाहन वासुदेव भैरद भानुरादिदेव पुरंदर अशोकस्तारण अस्तार सुरसौरी जनेश्वर अनुकूल सतावत पद्मी पदम निभीक्षण पदम नाभोरविंदाक्ष पदम गर्भ शरीर वृद महर्षि रिद्धो वृद्धात्मा महाक्षो गरुड़ध्वज अतुल सर्वो भीम सर्व समयज्ञो हविर्हरि सर्वलक्षण लक्षण्यो लक्ष्मीवान समितिंजय भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महिधरो महाभागो वेगवान वितासन उद्भव क्षोभनो देवा श्री गर्भा परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान असंस्थान अस्थानो ध्रुव परमर्दि परम स्पष्ट तुष्ट पुष्ट सुभीक्षण रामो विरामो बीर्जो मार्गो नियो नयो नः विरहशक्तिवतां श्रेष्ठो धर्मो धर्म विदुत्तम वैकुंठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुधनो व्याप्यो वायुरधोक्षज ऋतु सुदर्शना काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तारः स्थावर स्थानु प्रमाणं विजम्भीय अर्थो नर्थो महाकोशो महाभोगो महाधन अनिर्विण्ण अस्थिविष्ठो बुद्धमरियुखो महामख नक्षत्र नेमी नक्षत्री क्षम क्षामा समीहन यज्ञ यज्ञो महेज्यश्च क्रतु सत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृद मनोहरोजित क्रोधो वीरबाहुर्विर्धारण स्वापन शवशो व्यापी नैकात्मा नैक्रमकृत वत्सरो वत्सलो वत्सी धररत्न गर्भो धनेश्वर धर्म गुप्धर्म किद्धर्मी सद सतरम शत अक्षरमक्षरम अभिज्ञाता सहस्रांसुरविधाता कृतलक्षणा गभस्ति नेमी अस्वस्थ सिंहभूत महेश्वर आदिदेव महादेव देवेशो देववृद्ध गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातना शरीरभूत भृत भोक्ता कपीन्द्रो भूरि दक्षिणा सोमपोमृतप सोम पुरुजित पुरुषोत्तम विनयो जय सत्यसंधो दासार सात्वतां पति ज्यो विनयिता साक्षी मुकुंदो मित विक्रम अभ्यो निधिरनंतात्मा महोदधि संयंतक अजो महाव्य स्वभाव्यो जितामृत प्रमोदन आनंदो नंदनो नंद सत्यधर्मा त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति द्रिवदस्त्री तसाध्याक्षो महाशृंग कृतांत कृत महावराहो गोविंद सुसेन कनकांदी गुह्यो गंभीरो गहनो गुप्त चक्र गदाधर वेदा स्वांगोजित कृष्णो दृढ़ संकर्षणोच्युत वरुणो वारुणो वृक्ष पुष्पराक्षो महामना भगवान भगवानंदी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गति सतमः सुधन्वा खंड परशुर दारुणो द्रवीण प्रद दिवस प्रिकसर्दिग्व्यासो वाचस्पति रजो निज त्रिश्यामा सामगः सम निर्माणं भेषज भेषक सन्न्यासकृक्षम शान्तो निष्ठा शान्तिपरायणं शुभांग शान्तिद सृष्टा कुमुद कुबलेशय गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिय अनिर्वर्ति निवृत्तात्मा संक्षेप्ता क्षेम कृक्षव श्रीवत्सवक्षा श्रीवास श्रीपति श्रीवतांबर श्रीधर श्री स्त्रीशा श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीग्रह श्रेय श्रीमालयकत्राश्रय स्वच्छ शृंग सतानंदो नंदिर्ज्योति गणेश्वर विजितात्मा विधियात्मा सत्यकृतिर्चिन संशय उत्तीर्ण सर्व तक्षुर्णिश शाश्वत स्थिर भूषयो भूषणो भूतिर्विशोक सुखनाशन अचिरस्मानर्चिद कुंभो विशुद्धात्मा विशोधन अनिरुद्धो प्रतिरथ प्रधुम्नोमित विक्रम कालनेमी आविर सौरीशूर्जनेश्वर त्रिलोकामा त्रिलोकेशव। त्रिलोकात्मा त्रिलोकेश्वर केशव केशिया हरि कामदेव कामपाल कामी कांतकृतागम निर्देश बपुर विष्णु वीरो नंतो धनंजय ब्रह्मांडो ब्रह्म कृत ब्रह्मा ब्रह्म विवर्धन ब्रह्मविद ब्राह्मणे ब्रह्मी ब्रह्म अज्ञो ब्राह्मण प्रिय महाक्रमो महाक्रमा महातेजा महुरग महाक्रतुर्महायज्ञ महायज्ञो महावि अस्तु प्रिय स्तोतमस्तुतिरस्तु स्तोतारण प्रिय पुण्यपुरयिता पुण्य पुण्यकृतनामय मनोज वस्त्र तीर्थ करो वसुरेता वसुप्रद वसुप्रदो वासुदेव वसुर वसुमन्ना हवि सद्गति सत्कृति सताम सद्भुति सत्परायण सूरसेनो जदुश्रेष्ठ सन्निवास सुयामुन भूतावासो वासुदेव सर्वासुनिलयो नल दर्पहा दर्पदो दृप्तो दुर्धरो तथा पराजित विश्वमूर्तिरमहामूर्तिरदीप्तमूर्तिरमूर्तिमान् अनेक मूर्तिरव्यक्तः सत्मूर्तिरशतानन एको नैकः सवाकं किं यत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधव भक्तवत्सल सुवर्णवर्णो हे मांगो वरांगनान्दी विरहाविषमशून्य शीर्चलश्चल अमानि मानदो मान्यो लोक स्वामी त्रिलोक ध्रियका सुमेधा मेधाजो धन्य सत्यमेधा तराधर तेजो वृषो सुति दुधिध्र सर्वसहस्रवृतांबर प्रग्रहो निग्रहो व्यग्रो नेक्स्ट श्रृंगो गदाग्रज चतुर्मूर्तिश्च चतुर्बाहुश्च चतुर्भ्योश्च चतुर्गति चतुरात्मा चतुर्भावश्च चतुर्वेद विदिक्पात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह शुभांगो लोक सारंग सुतंतु वर्धन इंद्रक्रमा महाक्रमा कृतक्रमा कृतागम उद्भव सुंदरो सुंदो रत्नाभ सुलोचना अर्को बासना श्रृंगी जयंत सर्पिजयी सुवर्ण बिंदुर क्षोभ्य सर्वागीश्वरेश्वर महार्दो महागर्तो महाभूतो महानिधि कुमुदा कुंदरा कुंद पर्जन्य पानो नीलरा अमृतांशो मृत बपो सर्वज्ञ सर्वतोमुख सुलभ सुब्रत सिद्ध सद्रुधिस्तृतापना न्यग्रोधोदुम्बरो अस्तो न्यग्रोधोदुम्बरो अस्वश्चानुरान्ध्र सहस्रार्ची सप्तजीव सप्तपदा सप्तवाहन अमूर्तिर्नज्ञोर्चिन्तयो भयकृत भयनाशन अनुबृहत कृशागस्थूल गुण गुणो महान अधृत स्वधृत स्वास्य प्रागवंशो वंशवर्धन भारवृत कथितो योगी योगी सर्वकामद आश्रम श्रमण श्याम सुवर्णो भुज वायुवाहन धनुधरो धनुर्वेदो दंडी दमयितादम अपराजित सर्वजयो नियंता नियमो नियम सत्यवान सात्विक सत्य सत्य धर्म परायण अभिप्राय प्रिया प्रिय कृति प्रीति वर्धन विहाय सगतिर्ज्योति सुरुचिर हुत भुग विभु रविर्विरोचन सूर्य सविता रविलोचन अनंत हुत भुग भोक्ता सुखदो नयक जो ग्रज अनिर्वीर्ण सदामर्षि लोकाधिष्ठानम धूत सनातन सनातन तम कपिला कपिर्व्यय स्वस्ति the स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणा रौद्र कुंडली चक्री विक्रमर्जित शासन शब्दादिग सप्त सहस्र शिर सर्वरीकर अक्रूर पेसलो दक्षो दक्षिणम छविनाम्बर विद्वतमो वित्त भय श्रवण कीर्तन उतारणो दुष्कृति दुन्यो दुष्स्वप्नाशन विरहारक्षण संतो जीवन प्रजवस्थित अनंतो रूपोनंत सृजित मन्योर्भयापः चतुरस्त्रो गभीरात्मा विदिशो व्याधिशो दिश अनादिर्भुर्भुयो लक्ष्मी सुवीरो रुचिरांगद जननो जन्म जन्मादिर्भीमो भीम पराक्रम आधार निलयो धाता पुष्पहास प्रजाग्रह ऊर्ध्ववर्ग सत्पथाचार प्राणद प्रणवम प्रवणम पनम प्रमाणम प्राणनिलय प्राण वृत प्राण जीवन तत्व तत्विधेयकात्मा जन्म मृत्यु जराधिक भूर्भुवस्वरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्ञ यज्वा यज्ञांगो यज्ञवाहन यज्ञ कृतज्ञ वृतज्ञ यज्ञ भुग्य यज्ञासन यज्ञांत कृतज्ञ गुह्य मनमन्नाद एवच आत्मजोनि संजातो वैखान समगायन देवकी नंदन सृष्टा सीतिसा पापनाशन शंख बीरनंद की चक्री सांगर धनवा गदाधरा रथांग पानेर क्षुभ्य सर्पणायुध सर्पणायुध। ओम नमः। ओम नमो भगवते वासुदेवाय। अथ महात्मम अर्थात फलश्रुति। इतिदं कृष्णस्य केशवस्य महात्मनं नाम्ना सहस्रं दिव्यानां शेषेण प्रकीर्तितम य इदं शृणु या नित्यं यस्यापि प्रकीर्तयेत् न शुभं प्राप्नु या किञ्चित् समुद्रे च मानवः वेदाङ्गो ब्राह्मणः अस्या क्षत्रिये विजयी भवेत्। य वैश्यो धनस्मृतः यस्या। क्षुद्रसुखमाप्नुयात् धर्मार्थी प्राप्नुयात्मर्थार्थी चार्थमाप्नुयात् कामानो वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान सदोत्थाय शुचिहस्तगत मानसा सहस्रं वासुदेवस्य नामेतत् प्रकीर्तयेत्। यः स प्राप्नोति विपुलं ज्ञातिप्रधानमेव च अचलां श्रियमाप्नोति श्रियं प्राप्नोत्यनुत्तमं न भवं क्वचिदाप्नोति वृजं तेजस्य विद्वन्ति भद्रोगोद्भूति मान्यबलरूप गुणान्वित रोगार्तो मुच्येत रोगाद् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्थो मुच्येत आपद दुर्गाततीर्थ्यासु पुरुष पुरुषोत्तमम् अस्त्वं नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवासर्यो मत्सर्यो वासुदेव परायणं सर्वपाप्यशुद्धात्मा याति ब्रह्म सनातन तम न वासुदेव भक्तानां शुभं विद्वदे क्वचित् जन्मृतो जराव्याधि भवं नयोपजायते। इममस्त्वधियान श्रद्धा भक्ति समन्विता बीजतात्म सुख शांति श्रीकृति स्मृति कृतिभिः न क्रोधो न च मात्सर्य न लोभो न शुभामति भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमं दशचन्द्राकर्षण नक्षत्राखण्ड दिशो गुरुमोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनं ससुरासुरगन्धर्वय सचोर राक्षसम जगद्वसे वृद्धितं कृष्णस्य ससराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं गृहीति वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ च सर्वागनामाचार प्रथमं परिकल्पयेत आचार प्रभो धर्मो धर्मस्य प्रभुच्युत ऋषस्य पितरो देवा महाभूतानि धात्वा जंगम चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्मं च वेदा सहस्राणि विज्ञानमे तत्सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथिव्यभूतान् केशव त्रिलोक्यान् व्याप्यः भूतात्मा भुक्ते विश्वभुग्भ्यः इमम् अस्त्वं भगवतोर्विष्णुर्व्यासेन कृतितमः पठेति चेत् पुरुषश्रियं प्राप्नुषुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवापं भजन्ति ये पुष्पराक्षं न ते यान्ति प्राभवम्। ॐ ॐ नमो भगवते वासुदेवाय। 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 जय नारायण, जय नारायण। हे।